श्रीगणेशाय नमः। ॐ नमः शिवाय। ॐ सां शिवाय नमः। ॐ पार्वतये नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ गौराय नमः। ॐ गणेशाय नमः। ॐ कार्तिकेय नमः। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शिवाय। निशुम्भ शुम्भ मर्दिनी प्रचण्ड मुण्ड खण्डिनी वने रणे प्रकाशिनी भजामि विन्ध्यवासिनीं। त्रिशूलरत्नधारिणीं धराविघातहारिणीं गृहे गृहे निवासिनीं भजामि विन्ध्यवासिनीं। दरिद्रदुःखहारिणीं सतां विभूतिकारिणीं वियोगशोकहारिणीं भजामि विन्ध्यवासिनीम्। लसत्सुलोललोचनां लतां सदा वरप्रदां कपालशूलधारिणीं भजामि विन्ध्यवासिनीम्। करे मुदा गदाधरां शिवां शिवप्रदायिनीं वरावराननां शुभां भजामि विन्ध्यवासिनीम्। ऋषीन्द्रजामिनप्रदा त्रिदास्यरूपधारिणीं जले स्थले निवासिनीं भजामि विन्ध्यवासिनीम्। विशिष्टसृष्टिकारिणीं विशालरूपधारिणीं महोदरां विशालिनीं भजामि विन्ध्यवासिनीम्। पुरन्दरादिसेवितां मुरादिवंशखण्डिनीं विशुद्धबुद्धिकारिणीं भजामि विन्ध्यवासिनीम्। सुमनसवन्दितसुन्दरि माधवी चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिनि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते। हरिहर ब्रह्मसुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये। अनुदिन मर्चित कुंकुम धूसर भूषित वासित वाद्यनुते। कनकधरा स्तुति वैभव वंदित शंकर देशिक मान्य पदे। जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणत सुरेश्वरि भारति भार्गवी शोक विनाशिनि रत्नमये। मणिमय भूषित करण विभूषण शांति समावृत हास्य मुखे। नवनिधि दायिनि कलिमल हारिणि कामित फलप्रद हस्तयुते। जय जय हे मधुसूदन कामिनि विद्यलक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनाद सुपूर्णमये। घुम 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 शंख निनाद सुवाद्यनुते। वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। ॐ नमश्चण्डिकाय। मार्कण्डेय उवाच। ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। मधुकैटभ विद्रावि विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। महिषासुरनिर्नाशी भक्तान् सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तबीजवदे देवी चण्डमुण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। शुम्भ सैव निशुम्भस्य धूमाक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। अचिन्त्य रूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि। स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं ये त्वां मर्चयन्ति हि भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि द्विषतां नाशं विदेहि बलमुच्चकेः रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुरासुरशिरोरत्न निघृश्चरणे अम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचण्ड दैत्य दर्पगणे चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि जशो देहि द्विषो जहि। हिमाचल सुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। इन्द्राणीपति सद् भावपूजिते परमेश्वरी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। देवी प्रचंड दोर्दंड दैत्य दर्प विनाशिनी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। देवी भक्तजनो धाम दत्तानन्दोदयम्बिके। रूपं देहि जयं देहि जशो देहि द्विषो जहि। पत्नीं मनोरमा देवी मनोवृतानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नरः। स तु सप्तशती संख्या वरमाप्नोति सम्पदाम्। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनु सङ्गते कदा करिष्यसीह मां कृपा कटाक्षभाजनम्। अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दिगन्तवानपातने निरन्तरं वशीकृत प्रतीतनन्दनन्दने कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकप्रदीप्तघोरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशावलोचने कदा करिष्यसीह मां कृपा कटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्चिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भ कुम्भिकुम्भसुस्तनि प्रशस्तमन्दहास्यचूर्णपूर्णसौख्य सागरे कदा करिष्यसि मां कृपा कटाक्षभाजनम्। मृणालवालवल्लरीतरङ्गरङ्गदौर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्मिलन्मनोज्ञमुग्धमोहनाश्रय कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठके त्रिसूत्रमङ्गलीगुणत्रिरत्नदीप्तिदीदिते सलोलनीलकुन्तलप्रसून्नगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमान पुष्पमेखलागुणे प्रशस्तरत्न किङ्किणी कलाप मध्य मञ्जुले करीन्द्रशुण्डदण्डिकावरोह शोभ गोरुके कदा करिष्यसि हि मां कृपा कटाक्षभाजनम्। अनेक मन्त्रनाद मञ्जुनुप्ररारवस्खलत् समाज राजहंस वंशनिक्वनाति गौरवे विलोल हेम वल्लरी विडम्बि चारुचक्रमे कदा करिष्यसि हि मां कृपा कटाक्षभाजनम्। अनंत कोटि विष्णुलोक नम्र पद्मजार्चिते हिमाद्रिजा पुलोमजा विरिञ्चिजा वरप्रदे अपार सिद्धिरिद्धि दिग्ध सत्पदाङ्गुलीनके कदा करिष्यसि हि मां कृपा कटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी ब्रजेश्वरी प्रजाधिपे क्षीराधिके नमोऽस्तु ते। इतीदमद्भुतं स्तवं निशम्य भानुनन्दिनि करोतु सन्ततं जनं कृपा कटाक्षभाजनं भवेत् दैवसञ्चिता त्रिरूपकर्मनाशनं लभेत् तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम्। जय जय श्री राधे।